या सुगन्धास्यानासादि नवद्वाराखिलेन या दुरादर्शा सर्वसस्योदयार्थं या करीषिणी या नित्यपुष्टा सर्वाङ्गैः सौन्दर्यादिगुणैरपि ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मातर्लक्ष्मी नमस्तुभ्यं माधवप्रियमानिनी युवां विश्वस्य पितरावितरेतरयोगिनो समना किल मातस्त्वं मुना ततयोगिनी मम नाथेन देवश्च विमानश्च न सत्त्वयि त्वं वेदमानिनी वेदवेद्यः किल सते प्रियः त्वं मूलप्रकृतिर्देवी स चादिपुरुषः किल यस्त्वां मुरसि धत्तेऽम्ब कौस्तुभद्युति भासिते सत्त्वां नैवाच्युतः सर्वस्यात्यये सत्यपि त्यजेत् देवि त्वं ललनारत्नं देवोऽसौ पुरुषोत्तमः युवां युवानौ सततं युवयोर्न वयोधिकः त्वं पद्मिनी पद्मवक्त्रा पद्माक्षी पद्मविष्टरा पद्मद्वयधरा पद्मकोशोद्यस्य न शोभना पद्मकोशोद्यत्स न शोभना पद्महस्ता पद्मपादा पद्मनाभ मनःप्रिया पद्मोद्भवस्य जननी पद्मा च वरवर्णिनी अम्बां पीताम्बरश्रोणीं लम्बालकलसन्मुखीं बिम्बाधरोष्टीं कस्तूरिजम्बालतिलकां भजे रत्नोद्दीप्तसुमाङ्गल्य सूत्रवृत्तिशिरोधरां कुण्डलप्रभोद्दण्डगण्डमण्डलमण्डितां कुचकञ्चुकसञ्चारी हारनिष्कमनोहरां काञ्ची किङ्किणीमञ्जीर कङ्कणाद्यैरलङ्कृतां सुवर्णमण्डपे रत्नचित्रसिंहासनोत्तमे नमामि हरिणा साकमिन्दिरां कृतमन्दिरां ब्रह्माद्या विबुधश्रेष्ठां ब्रह्माण्याद्याः सुरङ्गानाः यां पूजयन्ते सेवन्ते सा मां पातु रमा सदा सर्वालङ्कारभरितौ सर्वज्ञा सर्वसद्गुणौ शर्वादिसर्वभक्तौ सर्वस्वदायकौ सुमुखौ सुन्दरतरौ सुनासौ सुखचित्तनौ सुराराधित पादाब्जौ रमानारायणौ स्तुमः चतुष्करपर्दाया देवी चतुरास्यादिभिः स्तुता चतुर्वेदोदितगुणा चतुर्मूर्तेर्हरेः प्रिया घृतप्रतीकां तां नित्यं घृतपूर्णान्नदायिनीं यथेष्टवित्तदात्रीं च नतोऽस्म्य भयदां श्रियं
वादिराजेन रचितं श्रीशेषगुणदर्पणम् इमं स्तवं पठन्मर्त्यः श्रीमान् सान्नात्र संशयः इति श्रीवादिराज पूज्यचरणविरचितं श्रीशेषगुणदर्पणस्तोत्रं सम्पूर्णं भारतीरमणमुख्यप्राणान्तर्गत श्रीकृष्णार्पणमस्तु। सन्मङ्गलानि भवन्तु।